देव्यै नमो नमः ध्यायामि ध्यानं समर्पयामि। ओम वंजे वांछित लाभाय चंद्राप्रकृतयेकरा निजारूढ़ं शूलधरां शैलपुत्रीं यशस्विनी प्रथम बालिकायां इति शैलपुत्रीमावाहयामि स्थापयामि पूजयामि ददानाकरपद्माभ्यामक्षमालाकमण्डलोः देवी प्रसीद मयि ब्रह्मचारिण्यमुत्तमाः प्रियबालिकायां ब्रह्मचारिणीमावाहयामि स्थापयामि पूजयामि। ओम पिण्डचप्रवरारूढा चण्डगोपास्त्रकैरुधा प्रसादन्तं देमह्यं चन्द्रघण्टेति विश्रुताः इदृतयबालिकायां चन्द्रघण्टादेवीमावाहयामि स्थापयामि पूजयामि। ओम सुरा सम्पूर्णकलशं हृदिलप्रोतमेव च प्रधानहस्तपद्माभ्यां कूष्माण्डाशुभदास्तु मे इति चतुर्थबालिकायां कूष्माण्डादेवीमावाहयामि स्थापयामि पूजयामि। ओम सिंहासनगता नित्यं पद्माश्रियकरत्वयाः शुभदास्तु सदा देवी स्कन्धमाता यशस्विनीः इति पंचमबालिकायां स्कन्धमातान्मावाहयामि स्थापयामि पूजयामि। चंद्रहासोज्ज्वलकर शार्दूलपरवाहन कात्यायनी शुभं दद्या देवी ध्यानवगादिनी इति षष्ठमबालिकायां कात्यायनीमावाहयामि स्थापयामि पूजयामि। एकवेणी जवाकर्णा पूर्णग्नास्करास्थिता लम्बोष्टिकर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसिता ताटङ्का कनकभूषण मर्धर्मूर्धध्वजकृष्णा कालरात्रिर्भयङ्करीः इति सप्तमबालिकायां कालरात्रीन्मावाहयामि स्थापयामि पूजयामि। ओम श्वेते वृषीमहमारूढा श्वेताम्बरवरासुतिः महागौरी शुभं दद्यान् महादेवप्रमोदः इति अष्टमबालिकायां महागौरीमावाहयामि स्थापयामि पूजयामि। सिद्धगन्धर्वयक्षाद्धैर्यैत्रिदूरभिः सेव्यमाना सदा भूयात् सिद्धिदासिद्धिदायिनीः इति नवबालिकायां सिद्धदात्रीन्मावाहयामि स्थापयामि पूजयामि। ओम ओम छातवेदसेषु नमाम सोमपरातीयतोऽनसहातिवेदः सनः वरजदुर्गाणि विश्वानावे वसिन्दुन्दुरितात्यग्निः तामग्निवर्णां तपसाज्वलन्तीं वै रोचनीं कर्मफलेषु जुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयाणव्योऽस्मान् स्वस्तिभिर्दुर्गाणि विश्वाः पूश्च पृथ्वी बहुलान भर्वे भवाद्लोकायतनया यशंयोः विश्वानिनो दुर्गः जातवेदस्यन्दन्ननावादुरजातिवर्षि अग्ने त्रिवन्मनसा गृणानो अस्माकं भूत्यपिता तनूनां प्रदनार्जकं सहमानमुग्रमग्निगुं वेम परमास्तदस्तात् सनः वर्षदुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रज्ञोषकमेभ्यो अध्वरेशसनाश्च होतानव्यस्ससश्चि स्वाञ्चा आग्नेतनवं पिप्रयस्मास्मञ्चसो भगमायुजुष्व गोभिर्जुष्टो मयिजो निषिक्तं तवे इन्द्रं विष्णोरनुसञ्चरेमः नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकैहमादयन्तः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् इति मध्ये इति दुर्गाम्बिका परदेवतान्मावाहयामि स्थापयामि इति पूजयामि। दुर्गाम्बिका परदेवतान्मावाहयामि स्थापयामि पूजयामि। ओम असुनीते प्रणस्माश्चुक्षुप्रणप्राणविहनो देहि भोगं जोग पश्येम सूर्यमच्चरं तामनमदे इन्द्रयान स्वस्ति अमृतं वै प्राण अमृतमापः प्राणानि वैधास्तान वैते स्वामीं सर्वजगन्नाथं यावत् पूजावसानकं तावन् भक्तिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु। अस्या ब्रह्मकलशस्योपरिमध्ये श्री नवदुर्गा देवतान्मावाहयामि। पक्कन పెట్టేయండి 5 సార్లు కలశం దగ్గర అక్షతలు सुस्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। श्री बालात्रिपुरसुन्दरी देव्यै नमो नमः इति प्राण प्रतिष्ठापनं कुर्यात् దంగత్వేన కొద్దిగా అక్షతలు తీసుకొని అమ్మవారిని ధ్యానం చేసుకోండి। ఓం బాలాత్రిపురసుందరీ దేవి ఓం హ్రీంకారాసన గర్భితానలశికాం సౌక్లీం కలాం బిభ్రతీం सौवर्णां वरदारिणीं वरसुदां दौतात्रिणोत्रोज्ज्वला वन्दे पुस्तकपाशमङ्कुशधरां सत्भूषितामुज्ज्वला त्वां गौरी त्रिपुरात्तरकलां श्रीचक्रसञ्चारिणीम् इति ब्रह्मकलशस्योपरिमध्ये अद्य दिने श्रीबालात्रिपुरसुन्दरी देवीमावाहयामि स्थापयामि पूजयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि सुवर्णनवरत्नकृतसिंहासनं समर्पयामि। श्री बालात्रिपुरसुन्दरी देवी नमो नमः। हस्तयोः अर्घ्यं समर्पयामि पादयोः पाठ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि। तदङ्गत्वेन शुद्धोदकस्नानं
ओम आपोहिष्टाम योभवः तानभूर्जेददातन महीरणाय चक्षसे योभस्यवतमोरसः तस्य भार्ये तेनः औषधीरिमादरः तस्मा अरन्धमामभो यस्य क्षयाय जिन्वद आपो जनयदाचनः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो मुआवः तां महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्धेयङ्गामश्वं वरुषाणहम् अश्वपूर्वां मृतमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपक्मये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारमार्द्रां जलं तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्मये श्रियं चंद्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण शतां त्वां वृणे आदित्यवर्णे तपसोदि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य फलानि तपसानुसन्तमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखः कीर्तिष्टमनिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमर्थिं च सर्वान् निर्नमे ग्रह गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीशिनीं ईश्वरीगुं सर्वभूतानां तामिहोपक्मये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागुं रूपमन्नस्यामहि श्रीश्रेतां यशः कर्तमेन प्रजाभूता मयि सम्भवकर्धम श्रियं वासय मे कुले मातरं पद्मवालिनीम् आपसृजन्तु स्निग्धानि चित्रीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावः चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोमावः आर्द्रां यक्करिणीं यष्टिं सुवर्णाभिममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावः तां महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गाबोधस्योश्वान् विन्धेयं पुरुषाणहम् यस्य प्रेतो भूत्वा धुयादाज्यमन्वहौ श्रियः पञ्चतः चञ्च श्रीकामः सततं जपेत् आनन्दकर्तमच्चैव चिक्लीतेति विश्रुताः ऋषयस्तेऽत्रयः पुत्रा स्वयं श्रीदेवी देवताः पद्मासने पद्मवोरु पद्माक्षी पद्मसम्भवे त्वं आम्बजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वधायितगोधायि धनदायि महादेवी धनं मे सुतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तश्वाजा विगोर्हन् प्रजानां भवति माता आयुष्मन्तं करोतु मः चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीम् उपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्विणं धर्मस्मृति वैनते यसोमं पिबतो पुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनेः न क्रोधो न समात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीषु उक्तं जपेत् सदा वर्षन्तु देविभा वरदिभोग्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विजोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले पद्मारपद्मं महिसन्निधस्त्वा यादा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तना विस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिकनकजैस्नाविदा हेमकुम्भैः नित्यं सा पद्महस्ता मम पतिभिः सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्राधनयं श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेवतां लोकैकदीपाङ्कुरा श्रीमन्मन्दगणाक्षलब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बीं सरसिजां वन्दे मुकुन्द प्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्नाम सर्वदा वराङ्कुशोपार्मवीतिमुद्राङ्करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां वरेहं वाञ्छगणेश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। ओम शांति शांति शांतिः। बुद्धेददातन महेरणाय चक्षसे योमस्यवतमोसः
చేసి